रभुजङ्गस्तुतिः लोकानाहूय सर्वाण्डमरुकनिन दैर्घोरसंसारमग्नान् तीतिं दयालुः प्रणतभयहरं कुञ्चितं वामपादम् उद्धृत्येदं विमुक्तेरयनमिति प्रत्ययार्थम् प्रद्वाह्निं सभायां कलयति नटनं यः सपाया नटेशहा दिगीशादिवन्यं गिरीश नचापं मुरारातिबानं पुरत्रा सहासं करीन्द्रातिचर्माम्बरं वेदवेद्यं महेशं सफेशं भजेऽहं नटेशम् समैस्तैश्च भूतैः सदानम्य सहस्तैश्च भूतैः मात्यं समस्तैकबन्धुं मनो दूरमेकम् अपस्मारनिघ्नं परं निर्विकारं महेशं सफेशं भजेऽहं नटेशम् दयालुं दयालुम्बरेण्यं रमानाथवन्द्यं महानन्दभूतं सदानन्दनृतं सभामध्यवासं चिदाकाशरूपं महेशं सभेशं भजेऽहं नटेशं सभानाथमाद्यं निशानाथभूषं शिवा वामभागम् भोजलास्यं कृपाङ्गवीक्ष्यं ह्युमापाङ्गदृश्यं महेशं सफेशं भजेऽहं नटेशम् दिवानाथरात्रि सवैश्वानराक्षं प्रजानाथ पूज्यं सदानन्दनृत्तम् चिदानन्दगात्रं परानन्दसौधं महेशं सफेशं भजेऽहं नटेशम् करे काहलीकं पदे मौक्तिकालिं गले कालकूटं तले सर्वमन्त्रम् मुके मंदा हासम पुजे नागराजम महे सम भजे हम नटे सम त्वा दन्यम सरन्यम नापस्यामी मदन्य प्रपन्नो स्तिकिंते ते दीना मदर देखियो पेख्शा तवासीत किमार्थम महे सम भजे हम नटे भवत्पादयुग्मं करेणावलम्बे सदा नृत्तकारिन् सभामद्यतेशे सदा भावये त्वां तदा दास्यसीष्टं महेशं सफेशं भजेऽहं नटेशं भूयः स्वामिञ्च निर्मेमनरमपि तथा मास्तु भूयः सुराणाम् साम्राज्यं तच्छ तावत् सुखलवरहितं दुःखदं नार्दये त्वां सन्तापज्ञं पुरारिधुरि च तव सभा मन्दिरे सर्वदात्वा नृत्यं पश्यन्वसेयं प्रमथगनवरैः साकमितद्विधेहि इति श्रीज्ञानसम्बन्धकृता श्रीनटेश भुजंगस्तुति संपूर्ण